नमः रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिरो मानुषेभ्यः ऊर्ध्वञ्च गातु वेशजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः ओम शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारो ओम शान्ति शान्ति शान्तिः भूमिर्भूम कुचो किंद कुचो भूमिर्भूम न वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इंद्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेन अविशा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इंद्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवो ओम ओषधय संवदन्ते सोमेन स राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि ओम ध्रुवं ध्रुवेन अभिषा तस्मै देवा अधिब्रुवन् अयं च ब्रह्मणस्पतिः गातुं यज्ञाय गातुं यज्ञपते दैवे स्वस्तिरस्तु नः स्वस्तिरो मानुषेभ्यः ऊर्ध्वञ्च गातु भेषजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः स्वामी पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यो वृतामृतत्वशेषानः यदन्नेनातिरोहति